ശ്രീമദ് ഭാഗവതം മൂന്നാമത് സ്കന്ധം 7வது അധ്യായം. അത സപ്തമോऽധ്യായഃ. ശ്രീശുക ഉവാച. ഏവം ബ്രുവാണം മൈത്രേയം ദ്വൈപായനസുതോ ബുധഃ പ്രണീയന്നിവ ഭാരത്യാ വിദുരപ്രത്യഭാഷത. विदुर उवाच. ब्रह्मन् कथं भगवतश्चिन्मात्रस्य विकारिणः लीलया चापि युज्येरन्निर्गुणस्य गुणाक्रियाः क्रीडायामुद्यमोर्भस्य कामस्य क्रीडिशान्यतः स्वस्तस्तृप्तस्य च कथं निवृत्तस्य सदान्यतः अष्ट्राक्षीद् भगवान् विश्वं गुणमय्यात्ममायया तया संस्थापयत्येतद् भूय प्रति अभिधास्यति. देशतः कालतो योऽसावस्थातस्वतोऽन्यतः अविलुप्तावबोधात्मा स युज्येता जया कथम्. भगवानेक एवैष सर्वक्षेत्रेष्वस्थितः अमुष्य दुर्भगत्वं वा क्लेशो वा कर्म भिक्कुतः. एतस्मिन् मे मनो विद्वन् खिद्यते अज्ञानसङ्कटे तन्न परानुद विभो कश्मलं मानसं महत्. श्रीशुक उवाच. स इत्थं चोदितक्षत्रा तत्त्वजिज्ञासुना मुनिः प्रत्याह भगवच्चित्तस्मयन्निव गतस्मयः. मैत्रेय उवाच. सेयं भगवतो माया यन्नयेन वृध्यते ईश्वरस्य विमुक्तस्य कार्पण्यमुत बन्धनम्. यदर्थेन विनामुष्य पुंस आत्मविपर्ययः प्रतीयत उपद्रष्टु स्वशिरश्छेदनादिकः. यथा जले चन्द्रमसः स्कम्भादिस्तत्कृतो गुणः दृश्यते सन्नपि द्रष्टुरात्मनो नात्मनो गुणः. स वै निवृत्तिधर्मेण वासुदेवानुकम्पया भगवद्भक्तियोगेन तिरोधते शनैरिह. यदेन्द्रियो परामोत द्रष्टात्मनि परेहरो विलीयन्ते तदा क्लेशा संसुप्तस्यैव कृत्स्नशः. अशेषसङ्क्लेशशमं विदधे गुणानुवादश्रवणं मुरारेः कुतः पुनस्तच्चरणारविन्द परागसेवा रतिरात्मलब्धा. विदुर उवाच. सञ्चिन्नः संशयो मह्यं तव सूक्तासि नाभिभो उभयत्रापि भगवन् मनो मे सम्प्रधावति. साध्वेतद्व्याकृतं विद्वन्नात्ममायायनं हरेः आभात्य पार्थं निर्मूलं विश्वमूलं न यद्बहिः. यस्य मूढो तमो लोके यस्य बुद्धेः परं गतः तावुभौ सुखमेदेते क्लेश्यत्यन्तरितो जनः. अर्थाभावं विनिश्चित्य प्रतितस्यापि नात्मनः तां चापि युष्मच्चरणसेवयाहं परानुदे.
यत्सेवया भगवतः कूटस्थस्य मधुद्विषः रतिरासो भवेत्तीव्रपादयोर्व्यसनार्दनः सृष्ट्वाग्रे महदादीनि सविकाराण्यनुक्रमात् तेभ्यो विराजमुद्धृत्य तमनुप्राविशद्विभुः यमाहुराद्यं पुरुषं सहस्राङ्घ्रियुरुबाहुकम् यत्र विश्व इमे लोकाः सविकासं समासते यस्मिन् दशविधः प्राणस्तेन्द्रियार्थेन्द्रियस्त्रिवृत् त्वयैरितो यतो वर्णास्तद्विभूतिर्वदस्व नः यत्र पुत्रैश्च पौत्रैश्च नतृभिः सह गोत्रजैः प्रजाविचित्रा कृतय आसन्याभिरीतं ततम् प्रजापतीनां सपतिश्चक्रुपे कान् प्रजापतीन् सर्गांशैवानुसर्गांश मनोन्मन्वन्तराधिपान् एतेषामपि वंशांश वंशानुचरितानि च उपर्यतश्च ये लोका भूमेर्मित्रात्मजासते तेषां संस्थां प्रमाणं च भूर्लोकस्य च वर्णय त्र्यङ्मानुषदेवानां सरीसृपपदत्रिणां वदनसर्गसंव्यूहं गार्भस्वेदव्यजोद्भिताम् गुणावतारै विश्वस्य सर्गस्थित्यप्ययाश्रयं सृजत श्रीनिवासस्य व्याक्षक्ष्वोदारविक्रमम् वर्णाश्रमविभागांश रूपशीलस्वभावतः ऋषीणां जन्मकर्मादिवेदस्य च विकर्षणम् यज्ञस्य च वितानानि योगस्य च पथप्रभो नैष्कर्म्यस्य च साङ्ख्यस्य तन्त्रं वा भगवत्स्मृतम् पाखण्डपदवैषम्यं प्रतिलोमनिवेशनं जीवस्य गतयो यास्य यावतेर्गुणकर्मजाः धर्मार्थकाममोक्षाणां निमित्तान्यविरोधतः वार्ताय दण्डनीतेश्च श्रुतस्य च विधिं पृथक् श्राद्धस्य च विधिं ब्रह्मन् पितॄणां सर्गमेव च ग्रहनक्षत्रताराणां कालावयवसंस्थितिम् तानस्य तपसो वापि यक्षेष्टापूर्तयो फलम् प्रवासस्तस्य यो धर्मो यश्च पुंस उतापदी येन वा भगवान् स्तुष्येत् धर्मयोनिर्जनार्दनः सम्प्रसीदति वा येषामेतदाज्ञाहि चानघ अनुव्रतानां शिष्याणां पुत्राणां च द्विजोत्तम अनापृष्टमपि ब्रूयुर्गुरवो दीनवत्सलाः तत्त्वानां भगवंस्तेषां कदिधा प्रतिसङ्क्रमः तत्रेमं कवुपासिरन् कवुस्विधनुषेरते पुरुषस्य च संस्थानं स्वरूपं वा परस्य च ज्ञानं च नैकमं यत्तद्गुरुशिष्यप्रयोजनम् निमित्तानि च तस्येह प्रोक्तान् अनघसूरिभिः
स्वेतो ज्ञानं कुतः पुंसां भक्तिर्वैराग्यमेव वा। एतान्मे पृच्छतः प्रश्नान् हरेः कर्म विवित्सया। ब्रूहि मे ज्ञस्य मित्रत्वादजया नष्टचक्षुषः। सर्वे वेदास यज्ञाश्च तपोदानानि चानघ। जीवाभयप्रदानस्य न कुर्वीरन् कलामपि। श्रीशुक उवाच। स इत्थमापृष्टपुराणकल्पः कुरुप्रधानेन मुनिप्रधानः। प्रवृद्धहर्षो भगवत्कथायां सञ्चोदितस्तं प्रहसन्निवाह। इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां तृतीयस्कन्धे सप्तमोऽध्यायः। श्रीहरये नमः। श्रीहरये नमः। श्रीहरये नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द। सद्गुरुनाथ महाराज की जय।